प्रमत्तः शापेनास्तं गमितमहिमा वर्षभोग्येण भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु तस्मिन्नद्रौ कतिचिदबला विप्रयुक्तः सकामी नीत्वा मासान् कनकवलय भ्रंशरिक्तः प्रकोष्ठः आषाढस्य प्रथमदिवसे मेघमाश्लिष्टसानु वप्रक्रीडा परिणतगज प्रेक्षणी भवति सुखिनो मन्यथा वृत्तिचेतः कण्ठाश्लेष प्रणयिनि जने किं पुनर्दूरसंस्थे प्रत्यासन्ने नभसि दयिता जीवितालम्बनार्ति जीमूतेन स्वकुशलमयीं हारयिष्यान् प्रवृत्तिं सप्रत्यग्रहीतजकुष्मै कल्पितार्घाय तस्मै पीतः प्रीतिप्रमुखवचनं स्वागतं व्यजहार धूमज्योतिसलिलमरुतां सन्निपातमेघ सन्देशार्थाङ्गपटुकरणैः प्राणिभिः प्रापणीया नित्योत्सुजातपरिगणयन् उच्चकस्तं ययाचे कामार्ता हि प्रकृतिपणाश्चेतनाचेतनेषु मन्दं मन्दं पवनश्चानुकूलो यथा त्वामश्चायं नगति मधुरं जातकस्ते सगन्धं गर्भाधानक्षणपरिचया